शनैश्चर कृत श्रीनरसिंहस्तुतिः। सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः। सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः। शनैश्चरस्तत्र नृसिंहदेवस्तुतिं चकारामलचित्तवृत्तिः। प्रणम्य साष्टाङ्गमशेषलोक किरीटनीराजितपादपद्मम्। श्रीशनिरुवाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशम् कल्याणकारकमशेष निजानुगानां सत्वं नृसिंहमहिदेहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थितया हि लक्ष्म्या ब्रह्मादिवन्द्यपदया स्थिरयान्यसेवि पादारविन्दयुगलं परमादरेण सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमागमशिरः प्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरं विचिन्त्यम् योगीश्वरैरपगताखिलदोषसङ्घैः सत्वं नृसिंहमयि देहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरास स्तम्भे हिरण्यकशिपुं य उदारभावः ऊर्वो निधाय उदरं नखरैर्ददार सत्वं नृसिंहमयि देहि कृपावलोकम्। यो नैजभक्तम् अनलाम्भुदिभूधरोग्र शृङ्गप्रपातविशदन्ति सरीसृपेभ्यः सर्वात्मकः परमकारुणिको ररक्ष सत्वं नृसिंहमयि देहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वराविषयवीतसमस्तरागाः विश्रान्तिमापुरविनाशवतीं पराख्यां सत्वं नृसिंहमयि देहि कृपावलोकम्। यद्रूपमुग्रपरिमर्दनभावशाली सञ्चिन्तनेन सकलाघविनाशकारी भूतज्वरग्रहसमुद्भवभीतिनाशं सत्वं नृसिंहमयि देहि कृपावलोकम्। यस्योत्तमं यश उमापतिपद्मजन्म शक्रादिदैवतसभासु समस्तगीतं शक्त्यैव सर्वशमलप्रशमैकदक्षं सत्वं नृसिंहमयि देहि कृपावलोकम्। इत्थं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्थं शनिं तं भक्तवत्सलः। श्रीनृसिंह उवाच प्रसन्नोऽहं शने तुभ्यं वरं वरय शोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। श्रीशनिरुवाच नृसिंहत्वं मयि कृपां कुरु देवदयानिधे मद्वासरस्तव प्रीतिकरः स्याद्देवतापते। मत्कृतं तत्परं स्तोत्रं
शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयेथाः तेषां त्वं लोकभावन। श्रीनृसिंह उवाच तथैवास्तु शनेऽहं वै रक्षो भुवनसंस्थितः भक्तकामान् पूरयिष्ये त्वं ममैकं वचः शृणु। त्वत्कृतं मत्परं स्तोत्रं यः पठेत् शृणुयाच्च यः द्वादशाष्टमजन्मस्थात् त्वद्भयं मास्तु तस्य वै। शनिर्नरहरिं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टाः जयेति मुनयो वदन्। श्रीकृष्ण उवाच इदं शनैश्चरस्याथ नृसिंहदेव संवादमेतत्स्तवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। इदं शनैश्चरस्याथ नृसिंहदेव संवादमेतत्स्तवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। श्रीनृसिंहस्तुतिः समाप्ता।